इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी प्रावोचत् यत् आत्मनिर्भर भारताभियानान्तर्गतं राष्ट्रं नूतनं कीर्तिमानम् अर्जयति। गृहमन्त्रिणा अमितशाहेन अद्य मणिपुरस्य राजधान्याम् इम्फाल नगर्यां 7 विकास परियोजनानाम् आधारशिला स्थापिता। 3 विकास परियोजना च समुद्घाटिता। कोविड-19 संक्रमणात् स्वास्थ्यलाभमितिः समेध्य 95.82% संवृत्ता। अपि च भारत ऑस्ट्रेलिया दलयोः मध्ये अनुवर्तमानायाः द्वितीय क्रिकेट निकष स्पर्धायाः द्वितीये दिने क्रीडावसानं यावत् भारतेन 5 क्रीडकाणां हानौ 77,200 धावनाङ्काः समर्जिताः। कोरोना महामारीं विरुध्य राष्ट्रम् ऐक्यभावनया युध्यति। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्रमोदी प्रावोचत् यत् आत्मनिर्भर भारताभियानान्तर्गतं राष्ट्रं नूतनं कीर्तिमानम् अर्जयति। अद्य प्रसारिते स्वीये मन की बात इति कार्यक्रमे प्रधानमन्त्री उक्तवक्तव्यं प्राकाशयत्। श्रीमता मोदिना अभिनव बैनर्जी यो हि दिल्ल्यां वसति इत्येतस्य अनुभवः चर्चितः। प्रोक्तं च यत् अभिनव बनर्जी अब्रवीत् यत् उपभोक्तारः भारते निर्मितानि वस्तूनि क्रेतुम् इच्छन्ति। आपणिकाश्च तेषाम् अनुरोधम् अनुपालयन्ति। प्रधानमन्त्री न्यगादीत् भारते अभिनवं परिवर्तनं दृष्टिपथम् आयाति। साम्प्रतं देशवासिनः भारतस्य उत्पादनानि समीहन्ते। अतः देशस्थाः जनाः आदिवसं प्रयोक्ष्यमाणानां वस्तूनां सूचेः निर्माणं कुर्वन्तु। अनन्तरं एतेषां वस्तूनां भारते एव निर्माण प्रक्रियां समारभन्तु। अत्रान्तरे अमुना वस्तुनिर्मातारः उद्योगिनः च विनिर्दिष्टाः यत् वैश्विकस्तरानुगुणं दैशिकं निर्माणं भवेत् इति सुनिश्चितं कुर्वन्तु। अत्रावसरे प्रधानमन्त्रिणा देशे विधीयमानाः नैके उपक्रमाः उपवर्णिताः। प्रोक्तं च उत्साह वचनबद्धता इति द्वयमपि अनुसृत्य वयं निर्धारितं लक्ष्यं प्राप्तुं शक्नुमः। न हि सन्ति युवभ्यः एतानि तावत् दुष्कराणि समाह्वानानि। नैव चास्ति किमपि असम्भवं कार्यम्। विगते चतुर्वर्षावधौ भारते शार्दूलानां संवर्धमान संख्याम् अवलम्ब्य प्रधानमन्त्रिणा तोषः प्रकटितः। एतदतिरिच्य श्रीमोदी सविशेषम् अवोचत् यत् तदीयं प्रशासनं कश्मीरे निर्मितं केसरं वैश्विकस्तरे समुन्नेतुं विद्यते यत्नरतम्। उपक्रमोऽयम् आत्मनिर्भर भारतस्य निर्माणेऽपि सहायकः सेत्स्यति। गृहमन्त्रिणा अमितशाहेन अद्य मणिपुरस्य राजधान्याम् इम्फाल नगर्यां 7 विकास परियोजनानाम् आधारशिला स्थापिता। 3 विकास परियोजना च समुद्घाटिता। अत्रावसरे गृहमन्त्री प्रावोचत् यत् मणिपुरस्य युवानः सूचना प्रौद्योगिक्यां दक्षाः विद्यन्ते। प्रधानमन्त्री नरेन्द्रमोदी अपि मणिपुरस्य यूनां दक्षतां जानाति। सममेव उक्तं यत् भाजपादलस्य कार्यकाले वर्षत्रये एव मणिपुरे अभूतपूर्वविकासो अजायत। शान्तिश्च प्रवर्तिता। गृहमन्त्रिणा विपक्षिणः अभिलक्ष्य निगदितं यत् इतः प्राक् प्रशासनैः पूर्वोत्तरक्षेत्रम् उपेक्षितम्। परं प्रधानमन्त्रिणा नरेन्द्रमोदिना स्वयमेव अत्रत्या 40 यात्रा विहिता। अत्रावसरे पूर्वोत्तरक्षेत्र विकास राज्यमन्त्री डॉ जितेन्द्रसिंहः अवोचत् यत् मणिपुरे भाजपा शासनानन्तरं राज्ये अशान्तेः स्थितिः समाप्तिं गता। विदेशमन्त्री एस जयशंकरः अद्य द्विदिवसीय यात्रायै कतरदेशं प्राप्तः।
असौ कतरस्य उपप्रधानमन्त्रिणा विदेशमन्त्रिणा च साकं सम्भाषणं करिष्यति। विदेशमन्त्रिरूपेण पदग्रहणानन्तरं जयशंकरस्य प्रथमेयं कतरयात्रा भविष्यति। यात्रावधौ विदेशमन्त्री द्विपक्षीय विषयान् समेत्य क्षेत्रीयान्ताराष्ट्रिय विषयेष् च विचारविमर्शं करिष्यति। भवन्तः भवत्यश्च संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः शृण्वन्ति। सममेव कार्यक्रमोऽयम् आकाशवाण्याः वेबफलके www.newsonair.com इत्यत्र न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र चापि उपलब्धो भविष्यति। देशे कोरोना महामारीतः आरोग्यं प्राप्तवतां जनानां प्रतिशतता 95.82 परिमिता संवृत्ता। भूयोऽपि 400,000 संक्रमिताः जनाः स्वस्थाः अभूवन्। इदानीं यावत् स्वस्थतां गतानां संख्या आहत्य 561,61,97 संजाता। प्रधानमन्त्री नरेन्द्रमोदी श्वः अपराह्ने 4:30 महाराष्ट्रस्य सांगलीतः पश्चिमबंगालस्य सालिमारं यावत् 100तमस्य कृषक रेलयानस्य हरितध्वज प्रदर्शन पुरस्सरं शुभारम्भं करिष्यति। विविध वस्तु परिपूरिते अस्मिन् याने शाकानां, पुष्पाणां, फलानां च पृथक् पृथक् रेलस्थात्रेष् अपरिमित भारारोपण सौविध्यं भविष्यति। प्रशासनेन शाकान्नानां परिवहने प्रतिशतं 50 मितम् अर्थसाहाय्यं प्रदत्तमस्ति। अवसरेऽस्मिन् गृहमन्त्री नरेन्द्रसिंह तोमरः, रेलमन्त्री पीयूषगोयलः च उपस्थास्यतः। जम्मूकश्मीरस्य शोपियां जनपदस्थे कानीगाम क्षेत्रे प्रवर्तिते संघर्षे सुरक्षाबलैः आतंकिद्वयं व्यापादितम्। आरक्षिमहानिदेशकः दिलबाग सिंहः प्रावोचत् यत् आतंकिनः अलबदर गुल्म सम्बद्धाः विद्यन्ते। स्रोतोभिः प्राप्य सूचनानुसारेण आरक्षिभिः तत्र अन्वेषणाभियानं प्रारब्धमासीत्। ईरानस्य तेहरान नगरे हिमपातकारणेन 10 पर्वतारोहिणः कालग्रासीभूताः। तत्रत्य वार्ताभिकरणानामनुसारेण एकस्याः नौकायाः चालकदलस्य 7 सदस्याः चक्रवातानन्तरं विलुप्ताः सूच्यन्ते। क्रिकेट क्रीडायां ऑस्ट्रेलिया देशस्य मेलबर्न नगरे अनुवर्तमानायां भारत ऑस्ट्रेलिया दलयोः द्वितीय निकष क्रिकेट स्पर्धायां द्वितीये दिने क्रीडावसानं यावत् भारतेन 5 क्रीडकाणां हानौ 77,200 धावनाङ्काः समर्जिताः। इतः प्राक् गतदिने ऑस्ट्रेलिया दलेन प्रथमक्रीडयता प्रथमपर्याये 95,100 धावनाङ्काः समर्जिताः आसन्। भारताय अजिंक्य रहाणे 4,100 अथ च रवीन्द्र जडेजा 40 धावनाङ्कान् समर्ज्य क्रीडारतौ वर्तेते। तृतीये दिने भारतं 82 धावनाङ्कानाम् आधिक्यं स्वीकृत्य अग्रे क्रीडिष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्रमोदी प्रावोचत् यत् आत्मनिर्भर भारताभियानान्तर्गतं राष्ट्रं नूतनं कीर्तिमानम् अर्जयति। गृहमन्त्रिणा अमितशाहेन अद्य मणिपुरस्य राजधान्यां इम्फाल नगर्यां 7 विकासपरियोजनानाम् आधारशिला स्थापिता। 3 विकासपरियोजना च समुद्घाटिता। कोविड-19 संक्रमणात् भारते स्वास्थ्यलाभमितिः समेध्य 95.82% संवृत्ता। अपि च ऑस्ट्रेलियादेशस्य मेलबर्न नगरे भारत ऑस्ट्रेलिया दलयोः मध्ये अनुवर्तमानायाः द्वितीय क्रिकेट निकष स्पर्धायाः द्वितीये दिने क्रीडावसानं यावत् भारतेन 5 क्रीडकाणां हानौ 77,200 धावनाङ्काः समर्जिताः। इति वार्ताः।